ॐ नमो भगवते वासुदेवाय। ॐ नमो नारायणाय। नारायणीयं दशकं 5 श्लोका 3। एवं च एवं च एवं च द्विपरार्ध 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 कालविगतौ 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 ईक्षाम् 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 एवं च द्विपरार्ध एवं च द्विपरार्ध एवं च द्विपरार्ध कालविगतौ ईक्षाम् कालविगतौ ईक्षाम् कालविगतौ ईक्षाम् कालविगतावीक्षाम् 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 एवं च द्विपरार्ध कालविगतावीक्षाम् एवं च द्विपरार्ध कालविगतावीक्षाम् एवं च द्विपरार्ध कालविगतावीक्षाम् सिसृक्षात्मिकाम् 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 एवं च द्विपरार्ध कालविगतावीक्षाम् सिसृक्षात्मिकाम् एवं च द्विपरार्ध कालविगतावीक्षाम् सिसृक्षात्मिकाम् एवं च द्विपरार्ध कालविगतावीक्षाम् सिसृक्षात्मिकाम् बिभ्राणे त्वयि बिभ्राणे त्वयि बिभ्राणे त्वयि चुक्षुभे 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 बिभ्राणे त्वयि चुक्षुभे बिभ्राणे त्वयि चुक्षुभे बिभ्राणे त्वयि चुक्षुभे त्रिभुवनी भावाय त्रिभुवनी भावाय त्रिभुवनी भावाय माया स्वयं माया स्वयं माया स्वयं बिभ्राणे त्वयि चुक्षुभे बिभ्राणे त्वयि चुक्षुभे बिभ्राणे त्वयि चुक्षुभे त्रिभुवनी भावाय त्रिभुवनी भावाय त्रिभुवनी भावाय माया स्वयं माया स्वयं माया स्वयं बिभ्राणे त्वयि चुक्षुभे त्रिभुवनी भावाय माया स्वयं बिभ्राणे त्वयि चुक्षुभे त्रिभुवनी भावाय माया स्वयं बिभ्राणे त्वयि चुक्षुभे त्रिभुवनी भावाय माया स्वयं एवं च द्विपरार्ध कालविगतावीक्षाम् सिसृक्षात्मिकाम् बिभ्राणे त्वयि चुक्षुभे त्रिभुवनी भावाय माया स्वयं एवं च द्विपरार्ध कालविगतावीक्षाम् सिसृक्षात्मिकाम् बिभ्राणे त्वयि चुक्षुभे त्रिभुवनी भावाय माया स्वयं एवं च द्विपरार्ध कालविगतावीक्षाम् सिसृक्षात्मिकाम् बिभ्राणे त्वयि चुक्षुभे त्रिभुवनी भावाय माया स्वयं मायातः खलु मायातः खलु मायातः खलु मायातः खलु मायातः खलु मायातः खलु कालशक्तिः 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 अखिल अदृष्टम् अखिल अदृष्टम् अखिल अदृष्टम् कालशक्तिरखिलादृष्टम् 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 स्वभावः अपि च स्वभावः अपि च स्वभावः अपि च मायातः खलु मायातः खलु मायातः खलु कालशक्तिरखिलादृष्टम् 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 स्वभावोऽपि च स्वभावोऽपि च स्वभावोऽपि च
मायातः खलु कालशक्तिरखिलादृष्टं स्वभावोऽपि च मायातः खलु कालशक्तिरखिलादृष्टं स्वभावोऽपि च मायातः खलु कालशक्तिरखिलादृष्टं स्वभावोऽपि च प्रादुर्भूय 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 गुणान् विकास्य गुणान् विकास्य गुणान् विकास्य प्रादुर्भूय गुणान् विकास्य प्रादुर्भूय गुणान् विकास्य प्रादुर्भूय गुणान् विकास्य विदधुः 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 तस्याः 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 विदधुस्तस्याः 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 सहायक्रियां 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 विदधुस्तस्या सहायक्रियां विदधुस्तस्या सहायक्रियां प्रादुर्भूय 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 गुणान् विकास्य गुणान् विकास्य गुणान् विकास्य विदधुस्तस्या सहायक्रियां विदधुस्तस्या सहायक्रियां विदधुस्तस्या सहायक्रियां प्रादुर्भूय गुणान् विकास्य विदधुस्तस्या सहायक्रियां प्रादुर्भूय गुणान् विकास्य विदधुस्तस्या सहायक्रियां प्रादुर्भूय गुणान् विकास्य विदधुस्तस्या सहायक्रियां मायातः खलु कालशक्तिरखिलादृष्टं स्वभावोऽपि च मायातः खलु कालशक्तिरखिलादृष्टं स्वभावोऽपि च मायातः खलु कालशक्तिरखिलादृष्टं स्वभावोऽपि च प्रादुर्भूय गुणान् विकास्य विदधुस्तस्या सहायक्रियां प्रादुर्भूय गुणान् विकास्य विदधुस्तस्या सहायक्रियां प्रादुर्भूय गुणान् विकास्य विदधुस्तस्या सहायक्रियां मायातः खलु कालशक्तिरखिलादृष्टं स्वभावोऽपि च प्रादुर्भूय गुणान् विकास्य विदधुस्तस्या सहायक्रियां मायातः खलु कालशक्तिरखिलादृष्टं स्वभावोऽपि च प्रादुर्भूय गुणान् विकास्य विदधुस्तस्या सहायक्रियां मायातः खलु कालशक्तिरखिलादृष्टं स्वभावोऽपि च प्रादुर्भूय गुणान् विकास्य विदधुस्तस्या सहायक्रियाम् एवं च द्विपरार्धकालविगतावीक्षां सिसृक्षात्मिकाम् एवं च द्विपरार्धकालविगतावीक्षां सिसृक्षात्मिकाम् एवं च द्विपरार्धकालविगतावीक्षां सिसृक्षात्मिकां बिभ्राणे त्वयि चुक्षुभे त्रिभुवनीभावाय माया स्वयं बिभ्राणे त्वयि चुक्षुभे त्रिभुवनीभावाय माया स्वयम् एवं च द्विपरार्धकालविगतावीक्षां सिसृक्षात्मिकां बिभ्राणे त्वयि चुक्षुभे त्रिभुवनीभावाय माया स्वयम् एवं च द्विपरार्धकालविगतावीक्षां सिसृक्षात्मिकां बिभ्राणे त्वयि चुक्षुभे त्रिभुवनीभावाय माया स्वयम् एवं च द्विपरार्धकालविगतावीक्षां सिसृक्षात्मिकां बिभ्राणे त्वयि चुक्षुभे त्रिभुवनीभावाय माया स्वयम् मायातः खलु कालशक्तिरखिलादृष्टं स्वभावोऽपि च मायातः खलु कालशक्तिरखिलादृष्टं स्वभावोऽपि च मायातः खलु कालशक्तिरखिलादृष्टं स्वभावोऽपि च प्रादुर्भूय गुणान् विकास्य विदधुस्तस्या सहायक्रियां प्रादुर्भूय गुणान् विकास्य विदधुस्तस्या सहायक्रियां प्रादुर्भूय गुणान् विकास्य विदधुस्तस्या सहायक्रियां मायातः खलु कालशक्तिरखिलादृष्टं स्वभावोऽपि च प्रादुर्भूय गुणान् विकास्य विदधुस्तस्या सहायक्रियां मायातः खलु कालशक्तिरखिलादृष्टं स्वभावोऽपि च
प्रादुर्भूय गुणान् विकास्य विदधुस्तस्याः सहायक्रियाम् मायातः खलु कालशक्तिरखिलादृष्टं स्वभावोऽपि च प्रादुर्भूय गुणान् विकास्य विदधुस्तस्याः सहायक्रियाम् एवं च द्विपरार्धकालविगतावीक्षां सिसृक्षात्मिकां बिभ्राणे त्वयि चुक्षुभे त्रिभुवनी भावाय माया स्वयम् मायातः खलु कालशक्तिरखिलादृष्टं स्वभावोऽपि च प्रादुर्भूय गुणान् विकास्य विदधुस्तस्याः सहायक्रियाम् एवं च द्विपरार्धकालविगितावीक्षां सिसृक्षात्मिकां बिभ्राणे त्वयि चुक्षुभे त्रिभुवनी भावाय माया स्वयम् मायातः खलु कालशक्तिरखिलादृष्टं स्वभावोऽपि च प्रादुर्भूय गुणान् विकास्य दुस्तस्याः सहायक्रियाम् एवं च द्विपरार्धकालविगतावीक्षां सिसृक्षात्मिकां बिभ्राणे त्वयि चुक्षुभे त्रिभुवनी भावाय माया स्वयम् मायातः खलु कालशक्तिरखिलादृष्टं स्वभावोऽपि च प्रादुर्भूय गुणान् विकास्य विदधुस्तस्याः सहायक्रियाम् एवं च द्विपरार्धकालविगता वीक्षां सिसृक्षात्मिकां बिभ्राणे त्वयि चुक्षुभे त्रिभुवनी भावाय माया स्वयम् मायातः खलु कालशक्तिरखिला दृष्टं स्वभावोऽपि च प्रादुर्भूय गुणान् विकास्य विदधुः तस्याः सहायक्रियाम् एवं च द्विपरार्धकालविगता वीक्षां सिसृक्षात्मिकां बिभ्राणे त्वयि चुक्षुभे त्रिभुवनी भावाय माया स्वयम् मायातः खलु कालशक्तिरखिला दृष्टं स्वभावोऽपि च प्रादुर्भूय गुणान् विकास्य विदधुः तस्याः सहायक्रियाम् एवं च द्विपरार्धकालविगता वीक्षां सिसृक्षात्मिकां बिभ्राणे त्वयि चुक्षुभे त्रिभुवनी भावाय माया स्वयम् मायातः खलु कालशक्तिरखिला दृष्टं स्वभावोऽपि च प्रादुर्भूय गुणान् विकास्य विदधुः तस्याः सहायक्रियाम्